निग्रहः रघुवंश समुद्भूतो राघवो भरताग्रजः कौसल्यातनयो रामो विश्वामित्रः प्रियङ्करः काटकारी सुबाहुग्नो बलातिबलमन्त्रवान् अहल्या शापविच्छेदी प्रविष्टजनकालयः स्वयंवरसभा संस्थः ईशचापप्रभञ्जनः जानकी परिणेता च जनकाधीश संस्तुतः यमदग्नितनो जात पितृवाक्यप्रदीपालः सच्चराज्यः स लक्ष्मणः ससीतच्चित्रकूटस्थो भरताहितराज्यकः काकदर्पप्रहर्ता च दण्डकारण्यवासकः पञ्चवक्षां विहारी च स्वधर्मपरिपोषकः विराधः गस्त्रमुख्यः सम्मानितः पुमान् इन्द्रचापधरः खड्गः सायकः हरान्तको दूषणारी श्रीसरहरिपुरुषः ततः शूर्पणखानासा श्वेतावल्कलधारकः जटावान् पन्नसालास्तो मारीचबलमर्दकः पक्षिराकृतसंवादो रवितेजा महाबलः सबल्यानीतफलभुः हानुमत्परितोषितः सुग्रीवाभयदो दैत्यक्षेपणभासुरः सप्तसालसमुच्छेद वालिहृत्कपिसंवृतः वायुसूनुकृतासेनः शङ्खपम्पकुशासनः उदन्वक्तीरगशूरो विभीषणबलप्रदः सेतुबुद्ध्यैः